ॐ कालकालाय विद्महे कालातीताय धीमहि तन्नो कालभैरव प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेवश्चाय विद्महे विष्णुपत्नीश्चाय धीमहि तन्नो लक्ष्मी प्रचोदयात् एकदन्ताय नमः ॐ पार्वतीपुत्राय नमः ॐ गङ्गासूतनाय नमो नमः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात् ॐ भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिप्रान्तकाय त्रिकालकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मोक्षय मामृतात् त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मामृतात् ॐ hmm? अघोरोभ्योऽधोरोभ्यो घोरघोरतरेभ्यो सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूप्येभ्यो नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् ॐ महागणाधिपते नमः ॐ आदिपूजदेवताय नमो नमः हर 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 महादेव शंभो शंकर ओ निधन पत नम ओ निधनपतांकताय नम ओर्ध्वाय नम ॐ ऊर्ध्वलिङ्गाय नमः ॐ हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिलिङ्गाय नमः ॐ भवाय नमः ॐ भवलिङ्गाय नमः ॐ शर्वाय नमः ॐ शर्वलिङ्गाय नमः ॐ शिवाय नमः ॐ शिवलिङ्गाय नमः ॐ ज्वालाय नमः ॐ ज्वालालिङ्गाय नमः ॐ आत्माय नमः ॐ आत्मलिङ्गाय नमः ॐ परमाय नमः ॐ परमलिङ्गाय नमः ॐ नमस्ते वासुदेवाय नारायणाय नमः शिवाय सदाशिवाय श्रीमन्महादेवाय नमः ॐ रुद्राय नमः कालाय नमः कल्पाङ्गद्राय नमः ॐ वीराय नमः ॐ वीररुद्राय नमः ॐ महारुद्राय नमः हर हर हरिशिव शिव हर शम्भो भद्रव शङ्करदेव भवमुदुननचदराव हर हर शिव शम्भो मा हारतिगैकु नु हर हर महादेव शम्भो शङ्कर